अथाश्रमादुपावृत्तमन्तरा रघुनन्दनः। परिपप्रच्छ सौमित्रिम् रामो दुःखादिदम् वचः। तमुवाच किमर्थम् त्वमागतोपास्य मैथिली। यदा सा तव विश्वासाद्वने विरहिता मया। दृष्ट्वैवाभ्यागतम् त्वाम् मे मैथिलीम् त्यज्य लक्ष्मण। शङ्कमानम् महत्पापम् यत्सत्यम् व्यथितम् मनः। स्फुरते नयनम् सव्यम् बाहुश्च हृदयम् च मे। दृष्ट्वा लक्ष्मण दूरे त्वाम् सीता विरहितम् पथि। एवमुक्तस्तु सौमित्रिर्लक्ष्मणः शुभलक्षणः। भूयो दुःखसमाविष्टो दुःखितम् राममब्रवीत्। न स्वयम् कामकारेण ताम् त्यक्त्वाहमिहागतः। प्रचोदितस्तयैवोग्रैस्त्वत्सकाशमिहागतः। आर्येणेव परिक्रुष्टम् लक्ष्मणेति सुविस्वरम्। परित्राहीति यद्वाक्यम् मैथिल्यास्तच्छ्रुतिम् गतम्।